బాబాయ్ కొంచెం వెనకరా అన్నా, కొంచెం వెనకమ్మా. కొంచెం జరగండి సార్, కొంచెం వెనకరండి సార్. బయట
गुरु साई चरण नाम धैर्यम यजमानस्यं सकुटुंबस्यं यजमानस्यं दंतावली गोत्रोद्भवस्यं यजमानस्यं गोपी नाम धैर्यम श्री लक्ष्मी नाम धैर्यम यजमानस्यं पुत्रकस्यं लिखिता नाम धैर्यम यजमानस्यं मोक्षिता नाम धैर्यम यजमानस्यं रामेश्वरं नाम धैर्यम पुत्रकस्यं पितृशैतेज नाम धैर्यम प्रपत्रेजमेदिस्यं पवित्रा नाम धैर्यम पुत्रकस्यं प्रतीक नाम धैर्यम यजमानस्य वीरन्द्रमाष्ट गोत्रोद्भवस्यं पिंचर श्रीकांत नाम धैर्यम पितर कृष्णदेशन्या नाम धैर्यम यजमानस्यं वीरन्द्र महर्षि अपिरुन्द्र महर्षि गोत्रोद्भवस्यं यजमानस्यं वाणिप्रिया नाम धैर्यम नागप्रतिष्ठा नाम धैर्यम नागप्रेक्षा नाम धैर्यम नागदीक्षा नाम धैर्यम यजमानस्यं राजवल्ली गोत्रोद्भवस्यं सुब्बయ్య नाम धैर्यम कामेश्वर नाम धैर्यम पुत्रकस्य मुरली नाम धैर्यम धर्मपत्नीकं सुजाता नाम धैर्यम पुत्रकस्य दिनेश नाम धैर्यम सतीश नाम धैर्यम यजमानस्यं कुंकुल गोत्रोद्भवस्यं सुधाकर नाम धैर्यम धर्मपत्नीकं ललिता नाम धैर्यम पुत्रकस्य शिवा नाम धैर्यम धर्मपत्नीकं स्वर्ण नाम धैर्यम यजमानस्यं सकुटुंबस्यं नाम धैर्यम पुत्रकस्य रवि नाम धैर्यम धर्मपत्नीकं रमादेवी नाम धैर्यम पुत्रकस्य पिंजर चंदू नाम धैर्यम दीपक नाम धैर्यम यजमानस्यं उदयेंद्र गोत्रोद्भवस्यं यजमान श्रीनिवास नाम धैर्यम धर्मपत्नीकं यजमानस्यं ज्योति नाम धैर्यम पुत्रकस्य काशी गोत्रोद्भवस्यं रवि नाम धैर्यम धर्मपत्नीकं आदिलक्ष्मण नाम धैर्यम यजमानस्य पुत्रकस्य पितृ संदीप नाम धैर्यम यजमानस्यं काशी गोत्रोद्भवस्यं नागेश्वर नाम धैर्यम धर्मपत्नीकं यजमानस्य राजम्म नाम धैर्यम पुत्रकस्य पितृ नाम धैर्यम धर्मपत्नीकं श्रीजा नाम धैर्यम यजमानस्य माधवराय गोत्रोद्भवस्यं यजमानस्य विधि कुमार नाम धैर्यम राजराजेश्वरी नाम धैर्यम पुत्रकस्य निवेदिता नाम धैर्यम जस्मिता नाम धैर्यम शिवानी नाम धैर्यम यजमानस्य अद मातृभ्यः अद यजमानस्य सरस्वतम नाम धैर्यम गणपति गोत्रोद्भवस्यं श्रीनिवास नाम धैर्यम विद्या नाम धैर्यम पुनर्विका नाम धैर्यम यजमानस्यं सकुटुंबस्यं हरित गोत्रोद्भवस्यं यजमानस्यं भावनस्यं वेणु नाम धैर्यम द्रौपदीजमदिस्यं सरिता नाम धैर्यम पुत्रकस्य यजमानस्यं आर्य वेंकटसाय नाम धैर्यम पृथ्वीसाई नाम धैर्यम यजमानस्यं सकुटुंबस्यं यजमानस्यं सबान्धवस्यं धैर्य अभय आयुः आरोग्य ऐश्वर्य फल सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थं यजमानस्य नरघोष गंडदोष शत्रुदोष मृत्युदोष निवारण परिहार सिद्ध्यर्थं अतिशीघ्रमे ऋण विमोचन फल सिद्ध्यर्थं सर्वजन आकर्षण फल सिद्ध्यर्थं मम गृहे सर्वकार्य आनुकूलता फल सिद्ध्यर्थं महालक्ष्मी धनलक्ष्मी देवता नित्य निवास योग्यता अनुग्रह प्रसादेन पुत्रकस्य पुत्रिकस्य उन्नत उद्योग अनुग्रह प्रसादेन व्यवसायादि व्यापारादि दिने दिने अभिवृद्धि सिद्ध्यर्थं कुलदेवता इष्टदेवता स्थलदेवता अनुग्रह प्रसादेन श्री कनकदुर्गा देवता अनुग्रह प्रसादेन आदौ निर्विघ्नेन फलिसम आवाप्यर्थं श्री चतुर्भुज महा गणाधिपति देवता आराधनं कर्म करिष्यामः। अंदर गुणमानस्य पुलिवेंद्र गोत्रोद्भवस्य यजमानस्य
चिन्नय्य नामधेयस्यां यजमानस्यां दर्पत्रे समितिस्यां यजमानस्यां सुमति नामधेयस्य पुत्रकस्यां कल्याण नामधेयस्य यजमानस्यां भारद्वाजस्य गोत्रपणि महेश्वरं विश्ववेदसो अस्य यज्ञस्य सुकृतः स्वाहा कद्रुद्रागप्रदेदसे मेरुष्टमागतव्यसे ओचे वसन्तमगमृते स्वाहा आप्यागस्य समेतते विश्वदस्य मर्ष्णियं भवामाजस्य संगते स्वाहा अप्सरे सोमो अप्रवीतं दर्विश्वानभेषजा अग्निञ्च विश्वचं ब्रह्मापस्य विश्ववेशजे स्वाहा गौरीमीमागसलिलानि तक्षत्येकपदे द्रुपदे भृङ्गायम् अपागं वेदागं सृजनपदे स्वाहा स्वना पृथ्वी भवान् क्षरानिवेक्षणे यच्छान सम्मसप्रभा स्वाहा क्षेत्रस्य पदनाभयकं भूतेनेव जिगामसि गामश्वं वशत्नवासनां निरादिदृशे स्वाहा उपृद्धस्वाग्नेपतिजातृके नष्टा पूर्ते संसीयथा मयञ्चा पुनः स्वाहा मनवादागं सेवजन मेदग् स्वाहा इदं विश्वचक्रमे देहानृदेवनं समयदर्यो अरहात् मध्यभातिकं मज्जनेषु यद्धीदगतसत्यप्रजातदस्मासद्ब्रह्मं देहि च स्वाहा ब्रह्मज्ञानं धर्मं पुरस्तादुसीमतु सुरुचो वेन आवः समुद्नियापमास्तविष्ठासदश्चयोनिमसदश्चयो स्वाहा इन्द्रं वो विश्वदस्वरिहवामहे जनेभ्यः अस्माकमस्तु केवल स्वाहा शुक्रन्ते अन्यत् जलन्ते अन्यत् शुभते हरिद्योनिवासे विश्वाहिमागमस्य स्वदावो भद्रादे कुशन्निहिराद्रस्त स्वाहा इन्द्राणि मासलादिषु शुभत्ने महाश्रमं नक्यस्य स्वाहा शमन्ते अग्निभिस्करचन्नस्तब्धसूर्यः शम्मातो महत्परपापक्षद स्वाहा यमाय सोमकं सुरत यमाय भूताहुरिः यमगं यज्ञागच्छत्यज्ञदूतो अनङ्कृत स्वाहा प्रजापतेन त्वदेता निम्नो विश्वाजातानि परिता बभूव यत्कामहस्ते जुमनस्कन्नो अस्तवैगुस्याम प्रगोडयिनां स्वाहा खगानश्रुताभुवधूति सदा वदस्सका आयङ्गो कृष्णरक्रमेतसन्मातरं पुनः पितरं च प्रयं स्वस्वाहा नमो अस सर्पेभ्यो एकेक पृथिवीमनो ये अन्तरिक्षे जीवितेभ्यः सर्पेभ्यो नमः स्वाहा केतं कृण्वन्न केतवेपे अपेक्षसे संशक्तिरगायिता स्वाहा सचित्रचित्तं चितयं तमस्व स्वाहा ब्रह्मादेवानां पदवीकवीनां शुक्राणां महिषोमृगानां सेनारुद्राणां दुष्पतिद्रवणानां सोमः पवित्रमते देवन् स्वाहा अनेन अभिदेवता प्रतिदेवता सदादित्यनामक हवनेन सर्वं यज्ञेषु सुप्रीनाद सर्वं श्री यज्ञेश्वरार्पितमस्तु रङ्गत्वेन रुद्रहवनाख्यं कादं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्वमा भवोद्भवाय नमः स्वाहा वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो मनोन्मनाय स्वाहा अघोरेभ्यो तघोरेभ्यो घोरघोरते महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मण्यवाहे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः स्वाहा रुद्राय नमः ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवन् वासुन्दं यागिरिशं धाभिकागशि स्वाहा यामिशं गिरिशं हस्ते प्रशस्तवे शिवाङ्गिरकृतां दुर्माहिकं सेत्पुरुषं जगत् स्वाहा सुवेनमदसात्वाग्रहा उदैनं गोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सदृष्टाम्नयातन स्वाहा नमो श्रीलग्रीवाय सहस्राक्षाय मीदुषे अथोर्गेण सत्त्वानमहं तेभ्यो कर्णमः स्वाहा प्रमुञ्च धन्वनस्तमपयोराग्नियोज्यां याश्चते अस्ते श्वःपराता भगवो स्वाहा अवदत्य धनुस्वं सहस्रासुतेषुभे निशीर्यशल्यानामकाशुगोनस्तमना भव स्वाहा विचन्दनं कपर्दिनांशा नमस्ते स्वागतायानातदाय कृष्णवे उपाभ्यामुदते नमो बाहुभ्यां तवदन्वने स्वाहा परिते धन्वनो हेतिरस्मान् ऋणर्क विश्वतः अथो गेजिविस्तवहरस्मन्यते हिरक्तु स्वाहा नमो हिरण्यवाहवे सेनान्ये दिशाञ्जपतये नमः स्वाहा नमः सस्मिञ्जराय कृषीमते पथीनां पतये नमः स्वाहा नमो बकुलशाय बुद्ध्याधिनेन्नानां पतये नमः स्वाहा नमो हरिकेशाय उपवीतिने पुष्कानां पतये नमः स्वाहा नमो भवस्य हिते जगदां पतये नमः स्वाहा नमो रुद्राय तदाभिने क्षेत्राणां पतये नमः स्वाहा नमः सूत्राय हन्त्याय वनानां पतये नमः स्वाहा नमो रोहिताय स्तपतये वृक्षाणां पतये नमः स्वाहा परिपञ्चते स्थायूनां पतये नमः स्वाहा नमो निचैरवे परिचरागारण्यानां पतये नमः स्वाहा नमः सृगाभिभ्यो नमः अग्निगाय च प्रथमाय च स्वाहा नमः आशवे च जिराय च स्वाहा नमः पूर्वज
अग्रजाय च परजाय च स्वाहा नमो मध्यमाय च वदल्भाय च स्वाहा नमो च कन्याय च पत्न्याय च स्वाहा नमः सौभ्याय च प्रतिसर्गाय नमो गुरुवर्गाय च खल्याय च स्वाहा नमः श्लोक्याय च वसान्याय च स्वाहा नमो वन्याय च कक्षाय च स्वाहा नमः श्रवाय च प्रतिश्रवाय च स्वाहा नमः आशुषेनाय च सुरथाय च स्वाहा नमः शूराय च वभिन्नते च स्वाहा नमो ब्रह्मणे च रोहिणे च स्वाहा नमो बिल्वाहा नमो धूताय च प्रहिताय च स्वाहा नमो निषङ्गने च शुभमते च स्वाहा नमस्ते इक्ष्णेशवे च गुफने च स्वाहा नमः स्वागताय च सुरेश्मिकाय च स्वाहा नमो वास्तव्याय च वास्तुपाय च स्वाहा नमः सोमाय च रुद्राय च स्वाहा नमस्ताम्राय च अरुणाय च स्वाहा नमः शृङ्गाय च पशुपतये च स्वाहा नमः शिवाय च शुभतराय च स्वाहा नमस्तीध्वाय च मूल्याय च स्वाहा नमः पार्याय च वार्याय च स्वाहा नमः प्रतरणाय च उत्तरणाय च स्वाहा नमः आधार्याय च लाभ्याय च लभ्याय च स्वाहा नमः ऊर्याय च सूर्याय च स्वाहा नमः पन्नाय च पन्नसद्याय च स्वाहा नमः पगरमानाय च भिन्नते च स्वाहा नमः आख्यते च प्रख्यते च स्वाहा नमो विचिन्नतेभ्यो नमो विचिन्नतेभ्यो देवानाकुण्डतेभ्यः स्वाहा नमः आनीरतेभ्यो देवानाकुण्डतेभ्यः स्वाहा। జై భవానీ, నా పేరు గాయత్రి, బుచ్చిరెడ్డిపాలెం నుంచి మాట్లాడుతున్నాను. మేము శ్రీరామ్ నగర్ నుంచి వస్తున్నాము. ఇక్కడ అమ్మవారి గుడిలో 10 సంవత్సరాల నుంచి ప్రతి సంవత్సరం వచ్చి పొంగలు పెట్టుకుంటున్నాము. ఫస్ట్ కలశాలు మోసుకొని మా ఏరియా నుంచి ఇక్కడికి వచ్చి అమ్మవారికి అభిషేకం చేయించి అయిపోయాక పొంగలు పెట్టుకుంటాం. ప్రతి అమ్మవారు బాగా మొక్కులన్నీ తీరుస్తారు. చాలామంది అమ్మవారికి కలశాలు ఎత్తుకొని అందరం వచ్చాము. అమ్మవారికి అభిషేకం అయిపోయింది, పొంగల్ ఇప్పుడే స్టార్ట్ చేసాము. ప్రతి సంవత్సరం మేమంతా ఇలాగే వచ్చి మా ఫ్రెండ్స్ వీళ్ళంతా నా ఫ్రెండ్స్ ప్రతి సంవత్సరం ఇలాగే వచ్చి అమ్మవారికి అభిషేకం చేసుకొని పొంగలు పెట్టుకొని వెళ్తాము. ఏం మొక్కులు మొక్కుకున్నా అమ్మవారు బాగా తీరుస్తారు. తీర్చుకొని వచ్చి పొంగలు పెట్టుకొని మొక్కు చెల్లించుకుంటారు. ప్రతి సంవత్సరం అందరు ఇలాగే వస్తారు. అవునండి, ఏం మొక్కు మీ మొక్కు చెప్పండి, చెప్పేస్తా. शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म प्रणीमहे इन्द्रस्य निधि समापनातु सोमस्य లక్ష్మి అటు పెట్టేది మొక్క సెగ వస్తుంది. అటు పెట్టి సెగలా కట్టి సట్టు ఎంత రాదులే. మా అత్త రేపు టీవీలో పొంగల్ పెడుతున్నాం ఫ్రెండ్స్. పొంగలి వాష్ని బింది వేడి వేడి పొంగల్ కొంచెం
చెంచండి नमः शिवाय च सुभद्राय च स्वाहा नमस्तीध्वाय च कूल्याय च स्वाहा नमः पार्याय च वार्याय च स्वाहा नमः प्रतरणाय च उत्तरणाय च स्वाहा नमः आधार्याय च लार्याय